12வது தசகம், வராக அவதாரம், மோட்சாப்தி ராகம். स्वायम्भुवो मनुरतो जनसर्गशीलो दृष्ट्वा महिं समये सलिले निमग्नां सृष्टारमापशरणं भवदङ्घ्रिसेवा तुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजाः सृजति मय्यवनी निमग्ना सत्तानं सरोजभवकल्प्य तत्प्रजानाम् इत्येवमेष गदितो मनुना स्वयम्भू अम्बोरुहाक्ष तव पादयुगं व्यचीत। आहा विभो जलमहं आहा विभो जलमहं न्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि। इत्थं त्वदङ्घ्रियुगलं शरणाङ्गदोऽस्य नासापुटात् समभव शिशुकोल रूपी अङ्गुष्ठमात्र वपुरस्पतितपुरस्तात् भूयोतकुम्भिसदृशत् समजं मृदस्त्वाम् अप्रेतताविदमुदीक्ष्य भवन्तमुच्चैः विस्मेरतां विधिरगात् सहसूनुभिस्वै कोशावसिन्त्य महिमा किटिरन्दितो मे नासापुटात् किमु भवेत् अजितस्य माया। इत्थं विचिन्त्यति तदारिशैलमात्र सत्यो भवन् किल जगर्जित घोरघोरं तत्ते निधानम् उपकन्य जनस्तपःसत्ताः सत्यस्थितिस्ताश्च मुनयो नुनुगुर्भवन्तं तत्स्तोत्रहर्षुलमना परिणद्य भूयः तोयाशयं विपुलमूर्ति अवातरस्त्वम् ऊर्ध्वप्रसारी परिधूम्रविधूतरोमा प्रोक्षिप्तवालतिः अवाङ्मुखघोरगोणः तूर्णप्रतीर्णजलत परिपूर्णदक्षिणा स्तोतॄन्मुनीन् शिशिरयन्नवधेरित त्वम् अन्तर्जलं तदनुसङ्कुलनक्रचक्रं भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्तान् आकम्बयन् वसुमतीम् अगवेषयस्त्वं दृष्ट्वा तदैत्यहतकेन रसातलान्ते संवेशितां झटिति कूटकिटिर्विभो त्वम् आपातुकान्नवगणय्य सुरारिकेटां दंष्ट्राङ्गुरेण वसुताम् अतता सलीलम् अभ्युत्तरन्तरतरां दशनाग्रलग्न मुस्ताङ्गुराङ्गितविवादिकभीवरात्म उत्तूतघोरसलिलान् जलदोरुदञ्चन् क्रीटावराहवपुरीश्वर पाहि रोगात्। सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द।